नमः संस्कृताय तर्कसंग्रहः मूलवाचनं प्रत्यक्षप्रकरणं प्रत्यक्षलक्षणं भेदश्च तत्र प्रत्यक्षज्ञानकरणं प्रत्यक्षम् इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षं ज्ञानाकरणकं ज्ञानं प्रत्यक्षं तद्विविधं निर्विकल्पकं सविकल्पकं चेति। निर्विकल्पकं तत्र निष्प्रकारकं ज्ञानं निर्विकल्पकं यथेदं किंचित् सविकल्पकं सप्रकारकं ज्ञानं सविकल्पकं यथाडित्थोऽयं ब्राह्मणोऽयं श्यामोऽयमिति। सन्निकर्षः प्रत्यक्षज्ञानहेतुरिन्द्रियार्थसन्निकर्षः षड्विधः संयोगः संयुक्तसमवायः संयुक्तसमवेतसमवायः समवायः समवेतसमवायः विशेषणविशेष्यभावश्चेति। संयोगसन्निकर्षः चक्षुषा घटप्रत्यक्षजनने संयोगः सन्निकर्षः संयुक्तसमवायसन्निकर्षः घटरूपप्रत्यक्षजनने संयुक्तसमवायः सन्निकर्षः चक्षुः संयुक्ते घटे रूपस्य समवायात् संयुक्तसमवेतसमवायसन्निकर्षः रूपत्वसामान्यप्रत्यक्षे संयुक्तसमवेतसमवायः सन्निकर्षः चक्षुः संयुक्ते घटे रूपं समवेतं तत्र रूपत्वस्य समवायात् समवायसन्निकर्षः श्रोत्रेण शब्दसाक्षात्कारे समवायः सन्निकर्षः करणविवरवर्त्याकाशस्य श्रोत्रत्वात् शब्दस्याकाशगुणत्वात् गुणगुणिनोश्च समवायात् समवेतसमवायसन्निकर्षः शब्दत्वसाक्षात्कारे समवेतसमवायः सन्निकर्षः श्रोत्रसमवेते शब्दे शब्दत्वस्य समवायात् विशेषणविशेष्यभावसन्निकर्षः अभावप्रत्यक्षे विशेषणविशेष्यभावः सन्निकर्षः घटाभाववद्भूतलम् इत्यत्र चक्षुः संयुक्ते भूतले घटाभावस्य विशेषणत्वात् इन्द्रियाणां प्रत्यक्षप्रमाणत्वम् एव सन्निकर्षषट्कजन्यं ज्ञानं प्रत्यक्षं तत्करणमिन्द्रियं तस्मादिन्द्रियं प्रत्यक्षप्रमाणमिति सिद्धम्। अथ अनुमानप्रकरणम् अनुमानलक्षणम् अनुमितिकरणमनुमानम् अनुमितिलक्षणं परामर्शजन्यं ज्ञानमनुमितिः परामर्शः व्याप्तिविशिष्टपक्षधर्मताज्ञानं परामर्शः यथा वह्नि व्याप्य धूमवानयं पर्वतः इति ज्ञानं परामर्शः तज्जन्यं पर्वतो वह्निमान् इति ज्ञानमनुमितिः व्याप्तिः यत्र यत्र धूमः तत्र तत्र वह्निः इति साहचर्यनियमो व्याप्तिः पक्षधर्मता व्याप्यस्य पर्वतादिवृत्तित्वं पक्षधर्मताम् अनुमानभेदः अनुमानं द्विविधं स्वार्थं परार्थं च स्वार्थानुमितिः तत्र स्वार्थस्वानुमिति हेतुः तथा हि स्वयमेव भूयोर्दर्शनेन यत्र यत्र धूमस्तत्र तत्राग्निः इति महानसादौ व्याप्तिं गृहीत्वा पर्वतसमीपं गतः तद्गते चाग्नौ सन्दिहानः पर्वते धूमं पश्यन् व्याप्तिं स्मरति यत्र यत्र धूमस्तत्र तत्राग्निः इति तदनन्तरं वह्नि व्याप्य धूमवानयं पर्वतः इति ज्ञानमुत्पद्यते अयमेव लिङ्गपरामर्श इत्युच्यते। तस्मात् पर्वतो वह्निमान् इति ज्ञानमनुमितिरुत्पद्यते तदेतत् स्वार्थानुमानं परार्थानुमितिः यत्तु स्वयं धूमादग्निमनुमाय परं प्रति बोधयितुं पञ्चावयववाक्यं प्रयुज्यते तत्परार्थानुमानं यथा पर्वतो वह्निमान् धूमवत्वात् यो यो धूमवान् स स वह्निमान् यथा महानसं तथा चायं तस्मात् तथा इति। अनेन प्रतिपादिता लिङ्गात् परोप्यग्निं प्रतिपद्यते। पञ्चावयवाः प्रतिज्ञाहेतूदाहरणोपनयनिगमनानि पञ्चावयवाः पर्वतो वह्निमान् इति प्रतिज्ञा धूमवत्वादिति हेतुः यो यो धूमवान् स स वह्निमान् इत्युदाहरणं तथा चायमित्युपनयः तस्मात् तथेति निगमनम्।
यो यो धूमवान् स स वह्निमानित्युदाहरणं तथा चायमित्युपनयः तस्मात् तथेति निगमनं लिङ्गपरामर्शस्य अनुमानत्वं स्वार्थानमिति परार्थानमित्योर्लिङ्गपरामर्श एव करणं तस्माद् लिङ्गपरामर्शोऽनुमानं लिङ्गभेदः लिङ्गं त्रिविधम् अन्वयव्यतिरेकी केवलान्वयी केवलव्यतिरेकी चेति अन्वयव्यतिरेकी अन्वयेन व्यतिरेकेण च व्याप्ति मदन्वय व्यतिरेकी यथा वहनौ साध्ये धूमवत्वं यत्र धूमस्तत्राग्निः यथा महानसम् इत्यन्वय व्याप्तिः यत्र वह्निर्नास्ति तत्र धूमोऽपि नास्ति यथा ह्रदः इति व्यतिरेक व्याप्तिः केवलान्वयी अन्वयमात्र व्याप्तिकं केवलान्वयी यथा घटोऽभिधेयः प्रमेयत्वात् पटवत् अत्र प्रमेयत्वाभिधेयत्वयोर्व्यतिरेकव्याप्तिर्नास्ति सर्वस्यापि प्रमेयत्वादभिधेयत्वाच्च केवलव्यतिरेकी व्यतिरेकमात्रव्याप्तिकं केवलव्यतिरेकी यथा पृथिवीतरेभ्यो भिद्यते गन्धवत्वात् यदि तरेभ्यो न भिद्यते न तद्गन्धवत् यथा जलं न चेयं तथा तस्मान्न तथेति यत्र यद्गन्धवत् तदितरभिन्नमित्यन्वयदृष्टान्तो नास्ति पृथिवीमात्रस्य पक्षत्वात् पक्षः संदिग्धसाध्यवान् पक्षः यथा धूमवत्वे हेतौ पर्वतः सपक्षः निश्चितसाध्यवान् सपक्षः यथा तत्रैव महानसं विपक्षः निश्चितसाध्याभावान् विपक्षः यथा तत्रैव महाह्रदः हेत्वाभासाः सव्यभिचारविरुद्ध सत्प्रतिपक्षासिद्धबाधिताः पञ्च हेत्वाभासाः सव्यभिचारभेदः सव्यभिचारोनैकान्तिकः सत्त्रिविधः साधारणानुपसंहारिभेदात् साधारणः तत्र साध्याभाववद्वृत्तिः साधारणोनैकान्तिकः यथा पर्वतो बह्निमान् प्रमेयत्वादिति अत्र प्रमेयत्वस्य बह्न्यभाववति हृदे विद्यमानत्वात् असाधारणः सर्वसपक्षविपक्षव्यावृत्तः पक्षमात्रवृत्तिरसाधारणः यथा शब्दो नित्यः शब्दत्वादिति शब्दत्वं हि सर्वेभ्यो नित्येभ्यश्च व्यावृत्तं शब्दमात्रवृत्तिः अनुपसंहारी अन्वयव्यतिरिक्तदृष्टान्तरहितोऽनुपसंहारी यथा सर्वमनित्यं प्रमेयत्वादिति अत्र सर्वस्यापि प्रमेयत्वाद् दृष्टान्तो नास्ति विरुद्धः साध्याभावव्याप्तहेतुर्विरुद्धः यथा शब्दो नित्यः कृतकत्वादिति अत्र कृतकत्वं हि नित्यत्वाभावेन नित्यत्वेन व्याप्तम् सत्प्रतिपक्षः यस्य साध्याभावसाधकं हेत्वन्तरं विद्यते स सत्प्रतिपक्षः यथा शब्दो नित्यः श्रावणत्वात् शब्दवत् शब्दो नित्यः कार्यत्वाद् घटवत् असिद्धस्त्रिविधः आश्रयासिद्धः स्वरूपासिद्धः व्याप्यत्वासिद्धश्चेति आश्रयासिद्धो यथा गगनारविन्दं सुरभि अरविन्दत्वात् सरोजारविन्दवत् अत्र गगनारविन्दमाश्रयः स च नास्त्येव स्वरूपासिद्धो यथा शब्दो गुणश्चाक्षुषत्वात् अत्र चाक्षुषत्वं शब्दे नास्ति शब्दस्य श्रावणत्वात् व्याप्यत्वासिद्धः सोपाधिको हेतुर्व्याप्यत्वासिद्धः साध्यव्यापकत्वे सति साधनाव्यापकत्वमुपाधिः साध्यसमानाधिकरणात्यन्त भावाप्रतियोगित्वं साध्यव्यापकत्वं साधनवन्निष्ठात्यन्ताभावप्रतियोगित्वं साधनाव्यापकत्वं यथा पर्वतो धूमवान् वह्निमत्वादित्यत्रार्दिन्धनसंयोग उपाधिः यथा यत्र धूमस्तत्रार्दिन्धनसंयोगः इति साध्यव्यापकत्वं यत्र वह्निः तत्रार्दिन्धनसंयोगो नास्ति
अयोगलोके आर्द्रन्धनसंयोगाभावादिति साधनाव्यापकत्वम् एवं साध्यव्यापकत्वे सति साधनाव्यापकत्वादार्द्रन्धनसंयोग उपाधिः सोपाधिकत्वाद् बह्निमत्वं व्याप्यत्वासिद्धं बाधितः यस्य साध्याभावः प्रमाणान्तरेण पक्षे निश्चितः स बाधितः यथा वह्निरनुष्णो द्रव्यत्वादिति अत्रानुष्णत्वं साध्यं तदभाव उष्णत्वं स्पार्शनप्रत्यक्षेण गृह्यते इति बाधितम्। धन्यवादाः।